चालीसा संस्कृत रूप। गुरो पादरविन्देनु रजोरित कमलाशयं सच्चीकृत्य प्रपद्ये अहं रामयोऽसो अमृतं शुभं। बुद्धिहीनो अस्मि पवनसुततया प्रसन्नेन मे बलं बुद्धिं च विद्यां च देहि। जय हनुमानं ज्ञानगुणसिन्धुं कपिश्रेष्ठं बलशक्तिनिधिं रामदूतं महावीरं सीताशोकविनाशनम्। अञ्जनसूनुं महाबलान्तं वायुपुत्रं महामतिं श्रीरामो प्रियकरार्थं सर्वदा गतमानसम्। कञ्चनकायं पिङ्गाक्षं वज्रदेहं महाबलं दारपालं रघुपते सर्वकार्यसिद्धिदम्। विद्यावानं गुणीभक्तं तेजस्विनं कपीश्वरं रामकार्यरतं नितं सर्वदुःखविनाशनम्। पञ्चवक्त्रं दशभुजं चकुञ्जरासनमास्थितं दिव्यायुधधरं वीरं सर्वराक्षससंहारम्। लङ्कापुरीं लीलयैव प्लवमानं महाबलं दृष्ट्वा राक्षसनाथेन सर्वतरक्षितं ततो। दशग्रीवं संहत्य रामायादाय शाञ्चली विजयायाशिषं दत्त्वा रामेणाभ अर्चितोऽभवत्। सुग्रीवाय सहायं च राज्ये स्थाप्य महाबलं रामकार्यं समाप्येव रामेण प्रतिपूजित। सीतामातुः सङ्कटं हरत्वा रामसन्निधौ वसन्तं भक्तवात्सल्यं शिरसा वन्दते जनम्। अष्टसिद्धिनवनिधिं च कपिश्रेष्ठाय दत्तवान् रामभक्ताय सत्ताय भक्तानां कामदं प्रभुम्। सिद्धबुद्धिप्रदं वीरं कपिनायकम् अव्ययं सर्वदोषविनाशं च रामदूतं नमाम्यहम्। सङ्कटं हरं मे नित्यं हनुमन्नाम कीर्तनात् भूतप्रेतपिशाचादि दूरं जाति न संशय। नाशरूपम् अपि च दुःखं हनुमज्जपसङ्गत सर्वमङ्गलदाता च हनुमान् सदा गतिः। विद्यावान् गुणी भक्त सत्यशील दयापर रामकार्य समाजोक्त कपिवीरप्रियङ्कर। लङ्काविध्वंसकर्तारं रावणान्तकरं प्रभुं सीताशोकविनाशं च रामदूतं भजाम्यहम्। रामरक्षाविधानकं रामनामपरायणं रामभक्तिपरं नित्यं रामकार्यसुधारणम्। महाबलपराक्रान्तं सर्वशत्रुनिवारणं सर्वरोगनिवारणं च हनुमन्तं नमाम्यहम्। अञ्जनागर्भसम्भूतं वायुपुत्रं महाबलं सर्वविद्याविशारदं च रामदूतं नमाम्यहम्। जप्य हनुमन्नाम्ना सर्वपापक्षयो भवेत् सर्वकष्टविनाशश्च भवेत्येव न संशय। ध्यानं हनुमतो जस्य कायं पावनात्मनो
भवदुःखं विनश्येच्च सर्वत्र जयमाप्नुयात् कायो वज्रसमो पिङ्गो सत्यसन्ध कपीश्वर रामदूत सदा भव रामकार्यपरायण राम नाम महाशक्ति रामभक्तिपरायणं सर्वलोकवन्दं वीरं हनुमन्तं नमाम्यहम् रामेण यत्कृतं कार्यं सुग्रीवस्य च शासनं लङ्काविनाशनं चैव हनुमानेन साधितम् सीताशोकविनाशाय रावणस्य वधाय च सम्पूर्णं कार्यमेतच्च हनुमानेन कारितम् यो नित्यं हनुमत्स्तोत्रं पठति श्रद्धयान्वित सर्वसिद्धिं लभतेव रामलोके महीयते भूतप्रेतपिशाचादि दूरं याति पठन्ति च सर्वरोगविनाशाश्च हनुमज्जपतो भवेत् अष्टसिद्धिर्नवोनिधि भवति भक्तिवर्धनं रामभक्तिपरं नित्यं हनुमज्जपतो भवेत् रामदूतं महावीरं रामकार्यविनिमितं सर्वशत्रुनिवारणं च हनुमन्तं नमाम्यहम् अञ्जननन्दनं वीरं रामदूतं कपीश्वरं सर्वकष्टहरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् रामेणाभर्जितं नित्यं रामकार्यसाधकं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम प्रभावेन लङ्काविध्वंसकारकं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामदूतं महावीरं सर्वशत्रुनिवारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् पवनतनय सङ्कटहरण मङ्गलमूर्तिरूपो रामलखन सीतासहितो हृदयवसो सुरभूपो
चालीसा संस्कृत रूप। गुरो पादरविन्देनु रजोरित कमलाशयं सच्चीकृत्य प्रपद्ये अहं रामयोऽसो अमृतं शुभं। बुद्धिहीनो अस्मि पवनसुततया प्रसन्नेन मे बलं बुद्धिं च विद्यां च देहि। जय हनुमानं ज्ञानगुणसिन्धुं कपिश्रेष्ठं बलशत्रुनिधिं रामदूतं महावीरं सीताशोकविनाशनम्। अञ्जनसूनुं महाबलान्तं वायुपुत्रं महामतिं श्रीरामो प्रियकरार्थं सर्वदा गतमानसम्। कञ्चनकायं पिङ्गाक्षं वज्रदेहं महाबलं दारपालं रघुपते सर्वकार्यसिद्धिदम्। विद्यावानं गुणीभक्तं तेजस्विनं कपीश्वरं रामकार्यरतं नितं सर्वदुःखविनाशनम्। पञ्चवक्त्रं दशभुजं चकुञ्जरासनमास्थितं दिव्यायुधधरं वीरं सर्वराक्षससंहारम्। लङ्कापुरीं लीलयैव प्लवमानं महाबलं दृष्ट्वा राक्षसनाथेन सर्वतरक्षितं ततो। दशग्रीवं संहत्य रामायादाय शाञ्चली विजयायाशिषं दत्त्वा रामेणाभ अर्चितोऽभवत्। सुग्रीवाय सहायं च राज्ये स्थाप्य महाबलं रामकार्यं समाप्येव रामेण प्रतिपूजित। सीतामातुः सङ्कटं हरत्वा रामसन्निधौ वसन्तं भक्तवात्सल्यं शिरसा वन्दते जनः। अष्टसिद्धि नवनिधिं च कपिश्रेष्ठाय दत्तवान् रामभक्ताय सत्ताय भक्तानां कामदं प्रभुम्। सिद्धबुद्धिप्रदं वीरं कपिनायकम् अव्ययं सर्वदोषविनाशं च रामदूतं नमाम्यहम्। सङ्कटं हरं मे नित्यं हनुमन्नाम कीर्तनात् भूतप्रेतपिशाचादि दूरं जाति न संशय। नाशरूपम् अपि च दुःखं हनुमज्जपसङ्गत सर्वमङ्गलदाता च हनुमान् सदा गतिः। विद्यावान् गुणी भक्त सत्यशील दयापर रामकार्य समाजोक्त कपिवीरप्रियङ्कर। लङ्काविध्वंसकर्तारं रावणान्तकरं प्रभुं सीताशोकविनाशं च रामदूतं भजाम्यहम्। रामरक्षाविधानकं रामनामपरायणं रामभक्तिपरं नित्यं रामकार्यसुधारणम्। महाबलपराक्रान्तं सर्वशत्रुनिवारणं सर्वरोगनिवारणं च हनुमन्तं नमाम्यहम्। अञ्जनागर्भसम्भूतं वायुपुत्रं महाबलं सर्वविद्याविशारदं च रामदूतं नमाम्यहम्। जप्य हनुमन्नाम्ना सर्वपापक्षयो भवेत् सर्वकष्टविनाशश्च भवेत्येव न संशयो। ध्यानं हनुमतो जस्य कायं पावनात्मनो
भवदुःखं विनश्येच्च सर्वत्र जयमाप्नुयात् कायवज्रसमपिङ्गो सत्यसन्ध कपीश्वर रामदूत सदा भव रामकार्यपरायण राम नाम महाशक्ति रामभक्तिपरायणं सर्वलोकवन्दं वीरं हनुमन्तं नमाम्यहम् रामेण यत्कृतं कार्यं सुग्रीवस्य च शासनं लङ्काविनाशनं चैव हनुमानेन साधितम् सीताशोकविनाशाय रावणस्य वधाय च सम्पूर्णं कार्यमेतच्च हनुमानेन कारितम् यो नित्यं हनुमत्स्तोत्रं पठति श्रद्धयान्वित सर्वसिद्धिं लभतेव रामलोके महीयते भूतप्रेतपिशाचादि दूरं याति पठन्ति च सर्वरोगविनाशाश्च हनुमच्च पतो भवेत् अष्टसिद्धिर्नवोनिधि भवति भक्तिवर्धनं रामभक्तिपरं नित्यं हनुमच्च पतो भवेत् रामदूतं महावीरं रामकार्यविनिमितं सर्वशत्रुनिवारणं च हनुमन्तं नमाम्यहम् अञ्जननन्दनं वीरं रामदूतं कपीश्वरं सर्वकष्टहरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् रामेणाभर्जितं नित्यं रामकार्यसाधकं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम प्रभावेन लङ्काविध्वंसकारकं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामदूतं महावीरं सर्वशत्रुनिवारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् पवनतनय सङ्कटहरण मङ्गलमूर्तिरूपो रामलखन सीतासहितो हृदयवसो सुरभूपो
चालीसा संस्कृत रूप। गुरो पादरविन्देनु रजोरित कमलाशयं सच्चीकृत्य प्रपद्ये अहं रामयोऽसो अमृतं शुभं। बुद्धिहीनो अस्मि पवनसुततया प्रसन्नेन मे बलं बुद्धिं च विद्यां च देहि। जय हनुमानं ज्ञानगुणसिन्धुं कपिश्रेष्ठं बलशक्तिनिधिं रामदूतं महावीरं सीताशोकविनाशनम्। अञ्जनसूनुं महाबलान्तं वायुपुत्रं महामतिं श्रीरामो प्रियकरार्थं सर्वदा गतमानसम्। कञ्चनकायं पिङ्गाक्षं वज्रदेहं महाबलं दारपालं रघुपते सर्वकार्यसिद्धिदम्। विद्यावानं गुणीभक्तं तेजस्विनं कपीश्वरं रामकार्यरतं नितं सर्वदुःखविनाशनम्। पञ्चवक्त्रं दशभुजं चकुञ्जरासनमास्थितं दिव्यायुधधरं वीरं सर्वराक्षससंहारम्। लङ्कापुरीं लीलयैव प्लवमानं महाबलं दृष्ट्वा राक्षसनाथेन सर्वतरक्षितं ततो। दशग्रीवं संहत्य रामायादाय शाञ्चली विजयायाशिषं दत्त्वा रामेणाफ अर्चितोऽभवत्। सुग्रीवाय सहायं च राज्ये स्थाप्य महाबलं रामकार्यं समाप्येव रामेण प्रतिपूजित। सीतामातुः सङ्कटं हरत्वा रामसन्निधौ वसन्तं भक्तवात्सल्यं शिरसा वन्दते जनः। अष्टसिद्धि नवनिधिं च कपिश्रेष्ठाय दत्तवान् रामभक्ताय सत्ताय भक्तानां कामदं प्रभुम्। सिद्धबुद्धिप्रदं वीरं कपिनायकम् अव्ययं सर्वदोषविनाशं च रामदूतं नमाम्यहम्। सङ्कटं हरं मे नित्यं हनुमन्नाम कीर्तनात् भूतप्रेतपिशाचादि दूरं जाति न संशय। नाशरूपम् अपि च दुःखं हनुमज्जपसङ्गत सर्वमङ्गलदाता च हनुमान् सदा गतिः। विद्यावान् गुणी भक्त सत्यशील दयापर रामकार्य समाजोक्त कपिवीरप्रियङ्कर। लङ्काविध्वंसकर्तारं रावणान्तकरं प्रभुं सीताशोकविनाशं च रामदूतं भजाम्यहम्। रामरक्षाविधानकं रामनामपरायणं रामभक्तिपरं नित्यं रामकार्यसुधारणम्। महाबलपराक्रान्तं सर्वशत्रुनिवारणं सर्वरोगनिवारणं च हनुमन्तं नमाम्यहम्। अञ्जनागर्भसम्भूतं वायुपुत्रं महाबलं सर्वविद्याविशारदं च रामदूतं नमाम्यहम्। जप्य हनुमन्नाम्ना सर्वपापक्षयो भवेत् सर्वकष्टविनाशश्च भवेत्येव न संशयो। ध्यानं हनुमतो जस्य कायं पावनात्मनो
भवदुःखं विनश्येच्च सर्वत्र जयमाप्नुयात् कायवज्रसमपिङ्गो सत्यसन्ध कपीश्वर रामदूत सदा भव रामकार्यपरायण राम नाम महाशक्ति राम भक्ति परायण सर्वलोकवन्दं वीरं हनुमन्तं नमाम्यहम् रामेण यत्कृतं कार्यं सुग्रीवस्य च शासनं लङ्काविनाशनं चैव हनुमानेन साधितम् सीताशोकविनाशाय रावणस्य वधाय च सम्पूर्णं कार्यमेतच्च हनुमानेन कारितम् यो नित्यं हनुमत्स्तोत्रं पठति श्रद्धयान्वित सर्वसिद्धिं लभतेव रामलोके महीयते भूतप्रेतपिशाचादि दूरं याति पठन्ति च सर्वरोगविनाशाश्च हनुमच्च पतो भवेत् अष्टसिद्धिर्नवोनिधि भवति भक्तिवर्धनं रामभक्तिपरं नित्यं हनुमच्च पतो भवेत् रामदूतं महावीरं रामकार्यविनिमितं सर्वशत्रुनिवारणं च हनुमन्तं नमाम्यहम् अञ्जननन्दनं वीरं रामदूतं कपीश्वरं सर्वकष्टहरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् रामेणाभर्जितं नित्यं रामकार्यसाधकं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम प्रभावेन लङ्काविध्वंसकारकं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामदूतं महावीरं सर्वशत्रुनिवारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् पवनतनय सङ्कटहरण मङ्गलमूर्तिरूपो रामलखन सीतासहितो हृदयवसो सुरभूपो
उपनिषद संस्कृत रूप। गुरो पादरविन्देनु रजोरित कमलाशयं सच्चीकृत प्रपद्ये अहं रामयोऽसो अमृतं शुभं। बुद्धिहीनो अस्मि पवनसुततया प्रसन्नेन मे बलं बुद्धिं च विद्यां च देहि। जय हनुमानं ज्ञानगुणसिन्धुं कपिश्रेष्ठं बलशक्तिनिधिं रामदूतं महावीरं सीताशोकविनाशनम्। अञ्जनसूनु महाबलान्तं वायुपुत्रं महामतिं श्रीरामो प्रियकरार्थं सर्वदा गतमानसम्। कञ्चनकायं पिङ्गाक्षं वज्रदेहं महाबलं दारपालं रघुपते सर्वकार्यसिद्धिदम्। विद्यावानं गुणीभक्तं तेजस्विनं कपीश्वरं रामकार्यरतं नितं सर्वदुःखविनाशनम्। पञ्चवक्त्रं दशभुजं चकुञ्जरासनमास्थितं दिव्यायुधधरं वीरं सर्वराक्षससंहारम्। लङ्कापुरीं लीलयैव प्लवमानं महाबलं दृष्ट्वा राक्षसनाथेन सर्वतरक्षितं ततो। दशग्रीवं संहत्य रामायादाय शाञ्चली विजयायाशिषं दत्त्वा रामेणाभ अर्चितोऽभवत्। सुग्रीवाय सहायं च राज्ये स्थाप्य महाबलं रामकार्यं समाप्येव रामेण प्रतिपूजितो। सीतामातुः सङ्कटं हरत्वा रामसन्निधौ वसन्तं भक्तवात्सल्यं शिरसा वन्दते जनः। अष्टसिद्धि नवनिधिं च कपिश्रेष्ठाय दत्तवान् रामभक्ताय सत्ताय भक्तानां कामदं प्रभुम्। सिद्धबुद्धिप्रदं वीरं कपिनायकम् अव्ययं सर्वदोषविनाशं च रामदूतं नमाम्यहम्। सङ्कटं हरं मे नित्यं हनुमन्नाम कीर्तनात् भूतप्रेतपिशाचादि दूरं जाति न संशय। नाशरूपम् अपि च दुःखं हनुमज्जपसङ्गत सर्वमङ्गलदाता च हनुमान् सदा गतिः। विद्यावान् गुणी भक्त सत्यशील दयापर रामकार्य समाजोक्त कपिवीरप्रियङ्कर। लङ्काविध्वंसकर्तारं रावणान्तकरं प्रभुं सीताशोकविनाशं च रामदूतं भजाम्यहम्। रामरक्षाविधानकं रामनामपरायणं रामभक्तिपरं नित्यं रामकार्यसुधारणम्। महाबलपराक्रान्तं सर्वशत्रुनिवारणं सर्वरोगनिवारणं च हनुमन्तं नमाम्यहम्। अञ्जनागर्भसम्भूतं वायुपुत्रं महाबलं सर्वविद्याविशारदं च रामदूतं नमाम्यहम्। जप्य हनुमन्नाम्ना सर्वपापक्षयो भवेत् सर्वकष्टविनाशश्च भवेत्येव न संशयो। ध्यानं हनुमतो जस्य कायं पावनात्मनो
भवदुःखं विनश्येच्च सर्वत्र जयमाप्नुयात् कायवज्रसमपिङ्गो सत्यसन्ध कपीश्वर रामदूत सदा भव रामकार्यपरायण राम नाम महाशक्ति रामभक्तिपरायणं सर्वलोकवन्दं वीरं हनुमन्तं नमाम्यहम् रामेण यत्कृतं कार्यं सुग्रीवस्य च शासनं लङ्काविनाशनं चैव हनुमानेन साधितम् सीताशोकविनाशाय रावणस्य वधाय च सम्पूर्णं कार्यमेतच्च हनुमानेन कारितम् यो नित्यं हनुमत्स्तोत्रं पठति श्रद्धयान्वित सर्वसिद्धिं लभतेव रामलोके महीयते भूतप्रेतपिशाचादि दूरं याति पठन्ति च सर्वरोगविनाशाश्च हनुमच्च पतो भवेत् अष्टसिद्धिर्नवोनिधि भवति भक्तिवर्धनं रामभक्तिपरं नित्यं हनुमच्च पतो भवेत् रामदूतं महावीरं रामकार्यविनिमितं सर्वशत्रुनिवारणं च हनुमन्तं नमाम्यहम् अञ्जननन्दनं वीरं रामदूतं कपीश्वरं सर्वकष्टहरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्ति रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् रामेणाभर्जितं नित्यं रामकार्यसाधकं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम प्रभावेन लङ्काविध्वंसकारकं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामदूतं महावीरं सर्वशत्रुनिवारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् पवनतनय सङ्कटहरण मङ्गलमूर्तिरूपो रामलखन सीतासहितो हृदयवसो सुरभूपो
चालीसा संस्कृत रूप। गुरो पादरविन्देनु रजोरित् कमलाशयं सच्चीकृत प्रपद्ये अहं रामयोऽसो अमृतं शुभं। बुद्धिहीनो अस्मि पवनसुततया प्रसन्नेन मे बलं बुद्धिं च विद्यां च देहि। जय हनुमानं ज्ञानगुणसिन्धुं कपिश्रेष्ठं बलशत्रुनिधिं रामदूतं महावीरं सीताशोकविनाशनम्। अञ्जनसूनु महाबलान्तं वायुपुत्रं महामतिं श्रीरामो प्रियकरार्थं सर्वदा गतमानसम्। कञ्चनकायं पिङ्गाक्षं वज्रदेहं महाबलं दारपालं रघुपते सर्वकार्यसिद्धिदम्। विद्यावानं गुणीभक्तं तेजस्विनं कपीश्वरं रामकार्यरतं नितं सर्वदुःखविनाशनम्। पञ्चवक्त्रं दशभुजं चकुञ्जरासनमास्थितं दिव्यायुधधरं वीरं सर्वराक्षससंहारम्। लङ्कापुरीं लीलयैव प्लवमानं महाबलं दृष्ट्वा राक्षसनाथेन सर्वतरक्षितं ततो। दशग्रीवं संहत्य रामायादाय शाञ्चली विजयायाशिषं दत्त्वा रामेणाभ्यर्चितोऽभवत्। सुग्रीवाय सहायं च राज्ये स्थाप्य महाबलं रामकार्यं समाप्येव रामेण प्रतिपूजितो। सीतामातुः सङ्कटं हरत्वा रामसन्निधौ वसन्तं भक्तवात्सल्यं शिरसा वन्दते जनः। अष्टसिद्धि नवनिधिं च कपिश्रेष्ठाय दत्तवान् रामभक्ताय सत्ताय भक्तानां कामदं प्रभुम्। सिद्धबुद्धिप्रदं वीरं कपिनायकम् अव्ययं सर्वदोषविनाशं च रामदूतं नमाम्यहम्। सङ्कटं हरं मे नित्यं हनुमन्नाम कीर्तनात् भूतप्रेतपिशाचादि दूरं जाति न संशय। नाशरूपम् अपि च दुःखं हनुमज्जपसङ्गत सर्वमङ्गलदाता च हनुमान् सदा गतिः। विद्यावान् गुणी भक्त सत्यशील दयापर रामकार्य समाजोक्त कपिवीरप्रियङ्कर। लङ्काविध्वंसकर्तारं रावणान्तकरं प्रभुं सीताशोकविनाशं च रामदूतं भजाम्यहम्। रामरक्षाविधानकं रामनामपरायणं रामभक्तिपरं नित्यं रामकार्यसुधारणम्। महाबलपराक्रान्तं सर्वशत्रुनिवारणं सर्वरोगनिवारणं च हनुमन्तं नमाम्यहम्। अञ्जनागर्भसम्भूतं वायुपुत्रं महाबलं सर्वविद्याविशारदं च रामदूतं नमाम्यहम्। जप्य हनुमन्नाम्ना सर्वपापक्षयो भवेत् सर्वकष्टविनाशश्च भवेत्येव न संशयो। ध्यानं हनुमतो जस्य कायं पावनात्
महात्मनो भवदुःखं विनश्येच्च सर्वत्र जयमाप्नुयात् कायो वज्र समपिङ्गो सत्यसन्ध कपीश्वर रामदूत सदा भव रामकार्यपरायण राम नाम महाशक्ति रामभक्तिपरायणं सर्वलोकवन्दं वीरं हनुमन्तं नमाम्यहम् रामेण चत्कृतं कार्यं सुग्रीवस्य च शासनं लङ्काविनाशनं चैव हनुमानेन साधितम् सीताशोकविनाशाय रावणस्य वधाय च सम्पूर्णं कार्यमेतच्च हनुमानेन कारितम् जो नित्यं हनुमत्स्तोत्रं पठति श्रद्धयान्वित सर्वसिद्धिं लभतेव रामलोके महीयते भूतप्रेतपिशाचादि दूरं याति पठन्ति च सर्वरोगविनाशाश्च हनुमच्च पतो भवेत् अष्टसिद्धिर्नवोनिधि भवति भक्तिवर्धनं रामभक्तिपरं नित्यं हनुमच्च पतो भवेत् रामदूतं महावीरं रामकार्यविनिमितं सर्वशत्रुनिवारणं च हनुमन्तं नमाम्यहम् अञ्जननन्दनं वीरं रामदूतं कपीश्वरं सर्वकष्टहरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्ति रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् रामेणाभर्जितं नित्यं रामकार्यसाधकं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम प्रभावेन लङ्काविध्वंसकारकं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामदूतं महावीरं सर्वशत्रुनिवारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् पवनतनय सङ्कटहरण मङ्गलमूर्तिरूपो रामलखन सीतासहितो हृदयवसो
सुरभूप। चालीसा संस्कृत रूप। गुरो पादरविन्देनु रजोरित् कमलाशयं सच्चीकृत्य प्रपद्ये अहं रामयोऽसो अमृतं शुभं। बुद्धिहीनो अस्मि पवनसुततया प्रसन्नेन मे बलं बुद्धिं च विद्यां च देहि। जय हनुमानं ज्ञानगुणसिन्धुं कपिश्रेष्ठं बलशक्तिनिधिं रामदूतं महावीरं सीताशोकविनाशनम्। अञ्जनसूनुं महाबलान्तं वायुपुत्रं महामतिं श्रीरामो प्रियकरार्थं सर्वदा गतमानसम्। कञ्चनकायं पिङ्गाक्षं वज्रदेहं महाबलं दारपालं रघुपते सर्वकार्यसिद्धिदम्। विद्यावानं गुणीभक्तं तेजस्विनं कपीश्वरं रामकार्यरतं नितं सर्वदुःखविनाशनम्। पञ्चवक्त्रं दशभुजं चकुञ्जरासनमास्थितं दिव्यायुधधरं वीरं सर्वराक्षससंहारम्। लङ्कापुरीं लीलयैव प्लवमानं महाबलं दृष्ट्वा राक्षसनाथेन सर्वतरक्षितं ततो। दशग्रीवं संहत्य रामायादाय शाञ्चली विजयायाशिषं दत्त्वा रामेणाभ अर्चितोऽभवत्। सुग्रीवाय सहायं च राज्ये स्थाप्य महाबलं रामकार्यं समाप्येव रामेण प्रतिपूजित। सीतामातुः सङ्कटं हरत्वा रामसन्निधौ वसन्तं भक्तवात्सल्यं शिरसा वन्दते जनः। अष्टसिद्धिनवनिधिं च कपिश्रेष्ठाय दत्तवान् रामभक्ताय सत्ताय भक्तानां कामदं प्रभुम्। सिद्धबुद्धिप्रदं वीरं कपिनायकम् अव्ययं सर्वदोषविनाशं च रामदूतं नमाम्यहम्। सङ्कटं हरं मे नित्यं हनुमन्नाम कीर्तनात् भूतप्रेतपिशाचादि दूरं जाति न संशय। नाशरूपम् अपि च दुःखं हनुमज्जपसङ्गत सर्वमङ्गलदाता च हनुमान् सदा गतिः। विद्यावान् गुणी भक्त सत्यशील दयापर रामकार्य समाजोक्त कपिवीरप्रियङ्कर। लङ्काविध्वंसकर्तारं रावणान्तकरं प्रभुं सीताशोकविनाशं च रामदूतं भजाम्यहम्। रामरक्षाविधानकं रामनामपरायणं रामभक्तिपरं नित्यं रामकार्यसुधारणम्। महाबलपराक्रान्तं सर्वशत्रुनिवारणं सर्वरोगनिवारणं च हनुमन्तं नमाम्यहम्। अञ्जनागर्भसम्भूतं वायुपुत्रं महाबलं सर्वविद्याविशारदं च रामदूतं नमाम्यहम्।
जप्य हनुमन्नाम्न सर्वपापक्षयो भवेत् सर्वकष्टविनाशश्च भवेत्तेव न संशयो ध्यानं हनुमतो यस्य कायं पावनात्मनो भवदुःखं विनश्येच्च सर्वत्र जयमाप्नुयात् कायो वज्रसमो पिङ्गो सत्यसन्ध कपीश्वर रामदूत सदा भव रामकार्यपरायण राम नाम महाशक्ति रामभक्तिपरायणं सर्वलोकवन्दं वीरं हनुमन्तं नमाम्यहम् रामेण यत्कृतं कार्यं सुग्रीवस्य च शासनं लङ्काविनाशनं चैव हनुमानेन साधितम् सीताशोकविनाशाय रावणस्य वधाय च सम्पूर्णं कार्यमेतच्च हनुमानेन कारितम् जो नित्यं हनुमत्स्तोत्रं पठति श्रद्धयान्वित सर्वसिद्धिं लभतेव रामलोके महीयते भूतप्रेतपिशाचादि दूरं याति पठन्ति च सर्वरोगविनाशाश्च हनुमच्च पत भवेत् अष्टसिद्धिर्नवो निधि भवति भक्तिवर्धनं रामभक्तिपरं नित्यं हनुमच्च पतो भवेत् रामदूतं महावीरं रामकार्यविनिमितं सर्वशत्रुनिवारणं च हनुमन्तं नमाम्यहम् अञ्जननन्दनं वीरं रामदूतं कपीश्वरं सर्वकष्टहरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् रामेणाभर्जितं नित्यं रामकार्यसाधकं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम प्रभावेन लङ्काविध्वंसकारकं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामदूतं महावीरं सर्वशत्रुनिवारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामभक्तिपरायणं रामकार्यपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामभक्तिपरायणं रामकार्यसमायुक्तं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् राम नाम महाशक्तिं रामकार्यसमायुक्तं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् रामेण प्रियसखं च रामकार्यसुधारणं रामभक्तिपरं नित्यं हनुमन्तं नमाम्यहम् पवनतनया
सङ्कटहरण मङ्गलमूर्तिरूपो रामलखन सीतासहितो हृदयवसो सुरभूपो